ओम नमो भगवते वासुदेवाय। अथ श्री नारायण नारद संवादे पुरुषोत्तममासमाहात्म्ये श्रवणफलकथनं नाम कांस्यपुटदानमाहात्म्यं नाम 31 सूत उवाच इत्थं पतिव्रता धर्म माकर्ण्य नारदो मुनिः किंचित् प्रष्टुमना विप्र मुनिमाह पुरातनम्। नारद उवाच सर्वदानाधिकं कांस्य संपुटं परिकीर्तितम् एतत् कारणम् अव्यक्तं वद मे बदरीपते। श्रीनारायण उवाच एकदैतद्व्रतं ब्रह्मन्नचीकरदुमा पुरा तदा पृच्छन् महादेवं किं देयं दानमुत्तमम् येन सम्पूर्णतां याति व्रतं मे पौरुषोत्तमं तन्मे वद दया सिन्धो सर्वेषां हितहेतवे। तच्छ्रुत्वा मनसि ध्यात्वा ध्यायन् श्रीपुरुषोत्तमम् उमामजीगदच्छम्भो सर्वलोकहितैषिणीम्। श्रीमहादेव उवाच न शक्यं किंचिदेवास्ति दानं श्रीपुरुषोत्तमे व्रतपूर्णविधिं कर्तुम् अपर्णे छन्दसि क्वचित्। यद्यद्दानं गिरिसुते ह्युत्तमं परिकीर्तितं श्रीकृष्णवल्लभे मासि तत्सर्वं गौणताङ्गतं। तस्मादेतादृशं दानं नैवास्ति क्वापि सुन्दरी येन ते व्रतसम्पूर्तिर्भवेत् श्रीपुरुषोत्तमे। पुरुषोत्तममासेऽस्मिन् व्रतसम्पूर्णहेतवे ब्रह्माण्डं सम्पुटाकारं तदर्हं देयमङ्गने। न शक्यं तत्तु केनापि दातुं क्वापि वरानने तस्मादेतत्प्रतिनिधिं कृत्वा कांस्यस्य सम्पुटं तन्मध्ये पूरयित्वैव पूपांस्त्रिंशन्मितान् मुदा सप्ततन्तुभिरावृत्य सम्पूज्य विधिवत्प्रिये देयं विप्राय विदुषे व्रतसम्पूर्तिहेतवे एवं 30 देयानि सति वैभवे। इत्याकर्ण्यवचो रम्यं धूर्जटैरुपकारकम् अभिभवदुमाहृष्टं सर्वलोकहितैषिणी। 30 कांस्यानि विद्वद्भ्यः सम्पुटानि व्यतीर्यसा पूर्णं व्रतविधिं कृत्वा मुमोदातीव नारद। सूत उवाच इत्याकर्ण्य मुनिर्विप्रं नारायणवचोऽमृतं पुनराहाति तृप्तोऽसौ नामं पुनः पुनः। नारद उवाच सर्वेभ्यः साधनेभ्योऽयं मासः श्रीपुरुषोत्तमः वरीयान्निश्चयो मेद्य श्रुत्वा माहात्म्यमुत्तमम्। श्रुत्वापि जायते भक्त्या महापापक्षयो नृणां किं पुनः श्रद्धया कर्तुर्विधिना चेति मे मतिः। अतः परं न किञ्चिन्मे श्रोतव्यमवशिष्यते पीयूषात्यन्तसन्तृप्तो नान्यत्तोऽयं समीहते। सूत उवाच इत्युक्त्वा विरतो विप्रो नारदो मुनिसत्तमः अनीनमत्पादपद्मं पुनर्पुरातनमुनेः परम्। भारते जनुरासाद्य पुरुषोत्तममुत्तमं न सेवन्ते न शृण्वन्ति गृहासक्ता नराधमाः गतागतं भजन्तेऽत्र दुर्भगा जन्म जन्मनि पुत्रमित्रकलत्राप्तवियोगात् दुःखभागिनः। अस्मिन् मासे द्विजश्रेष्ठा नासच्छास्त्राण्युदाहरेत् न स्वपेत् परशय्यायां नालपेद वितथं क्वचित् परापवादान्न ब्रूयात् न कथञ्चित् कदाचन परान्नं च न भुञ्जीत न कुर्वीत परक्रियां वित्तशाठ्यमकुर्वाणो दानं दद्याद्विजातये विद्यमाने धने शाठ्यं कुर्वाणो रौरवं व्रजेत्। दिने दिने द्विजेन्द्राय दत्त्वा भोजनमुत्तमं दिवसस्याष्टमे भागे व्रती भोजनमाचरेत्। धन्यास्ते पुरुषा लोके ये नित्यं पुरुषोत्तमं
अर्चयन्ति विधानेन भक्त्या प्रेम पुरस्सरम् इन्द्रद्युम्नः शतद्युम्नो यौवनाश्वो भगीरथः पुरुषोत्तममाराध्य यजुर्भगवदन्तिकम् तस्मात् सर्वप्रयत्नेन संसेव्यः पुरुषोत्तमः सर्वसाधनतः श्रेष्ठः सर्वार्थफलदायकः गोवर्धनधरं वन्दे गोपालं गोपुरूपिणं गोकुलोत्सवमेशानं गोविन्दं गोपिकाप्रियम् कौण्डिन्येन पुरा प्रोक्तम् इमं मन्त्रं पुनः पुनः जपनमासं नयेद भक्त्या पुरुषोत्तममाप्नुयात् ध्यायेन्नवघनश्यामं द्विभुजं मुरलीधरं लसत्पीतपटं रम्यं सराधं पुरुषोत्तमं ध्यायं नयेन्मासं पूजयन् पुरुषोत्तमम् एवं यः कुरुते भक्त्या स्वाभीष्टं सर्वमाप्नुयात् गुह्याद् गुह्यतरं चैतन् न वाच्यं यस्य कस्यचित् मयापि कथितं नैव कस्याप्यग्रे तपोधना श्रोतव्यमेतत् सततं पुराणम् अभीष्टदं पावनमादरेण श्लोकैकमात्रश्रवणेन पुंसाम् अघानि सर्वाणि निहन्ति नूनम् गंगादि सर्वतीर्थेषु मज्जतो यत्फलं भवेत् तत्फलं शृण्वतस्तस्य माहात्म्यं श्रीहरेर्मुदा इलां प्रदक्षिणीकुर्वन् यत्पुण्यं लभते नरः तत्पुण्यं शृण्वतस्तस्य माहात्म्यं पौरुषोत्तमं ब्राह्मणो ब्रह्मवर्चस्वी क्षत्रियो वसुधाधिपः वैश्यो धनपतिर्भूयात् शूद्रः सत्तमतां लभेत् येऽन्ये किरातहूणाद्याः पशुचर्यापरायणाः ते सर्वे मुक्तिमायान्ति श्रुत्वा माहात्म्यमुत्तमम् पुरुषोत्तममाहात्म्यं लेखयित्वा द्विजन्वने सम्भूष्य वस्त्रभूषाभिर्विधिना यः प्रयच्छति कुलत्रयं समुद्धृत्य गोलोकं याति दुर्लभं यत्रास्ते गोपिकावृन्दैर्वेष्टितः पुरुषोत्तमः लिखित्वा धारयेद् यस्तु गृहे माहात्म्यमुत्तमं तद्गृहे सर्वतीर्थानि विलसन्ति निरन्तरम् मासोत्तमस्य महिमानमनन्तपुण्यं श्रुत्वा सुविस्मितधियो मुनयश्च सर्वे ऊचुश्च सूततनयं विनयेन विश्वक्सेनाङ्घ्रि सेवनविधौ निपुणा नितान्तं ऋषय ऊचुः सूत महाभाग धन्योऽसि त्वं महामते त्वन्मुखामृतपानेन कृतार्था स्मो वयं वृषं चिरञ्जीव सदा सूत पौराणिक शिरोमणि अस्तु ते शाश्वती कीर्तिर्जगत्पावन पावनी तुभ्यं प्रदत्तं निमिषालयस्थैर्ब्रह्मासनं पूज्यतमं मुनीशैः त्वदीयवक्त्राम्बुजनिर्गतश्री मुकुन्दवार्तामृतपानलोलैः विष्टरश्रवस एव विचित्रा विष्टरश्रवस एव पवित्रा यावदेव वितता भुवि कीर्तिः तावदत्र मुनिवर्य समाजे श्रीहरेर्वद कथां कमनीयाम् इत्थं द्विजासीर्वचनं प्रगृह्य प्रदक्षिणीकृत्य द्विजान् समस्तान् नत्वा गमद्देव नदीं स्वकीयं कृत्यं विधातुं स च सूतसूनुः अन्योन्यमूचुर्निमिषालयस्था वरिष्ठमाहात्म्यमिदं पुराणं मासस्य दिव्यं पुरुषोत्तमस्य समेहितार्थार्पणकल्पवृक्षम् इति श्रीबृहन्नारदीय पुराणे पुरुषोत्तममासमाहात्म्ये श्रीनारायण संवादे पुरुषोत्तममासमाहात्म्ये श्रवणफलकथनं नाम 31 श्रीपुरुषोत्तमार्पणमस्तु।